ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। श्रीभगवानुवाच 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 इमं विवस्वते योगं प्रोक्तवानहमव्ययम्। इमं विवस्वते योगं प्रोक्तवानहमव्ययम्। इमं विवस्वते योगं प्रोक्तवानहमव्ययम्। विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत्। विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत्। विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत्। एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः। एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः। एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः। सकाले नेह महता योगो नष्टः परन्तप। सकाले नेह महता योगो नष्टः परन्तप। सकाले नेह महता योगो नष्टः परन्तप। स एवायं मया तेद्य योगः प्रोक्तः पुरातनः। स एवायं मया तेद्य योगः प्रोक्तः पुरातनः। स एवायं मया तेद्य योगः प्रोक्तः पुरातनः। भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम्। भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम्। भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम्। अर्जुन उवाच अर्जुन उवाच अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः। अपरं भवतो जन्म परं जन्म विवस्वतः। अपरो भवतो जन्म परं जन्म विवस्वतः। कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिति। कथमेतद्विजानीयं त्वमादौ प्रोक्तवानिति। कथमेतद्विजानीयं त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच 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 बहूनि मे व्यतीतानि जन्मानि तव चार्जुन। बहूनि मे व्यतीतानि जन्मानि तव चार्जुन। बहूनि मे व्यतीतानि जन्मानि तव चार्जुन। तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप। तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप। तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप। अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन्। अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन्। अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन्। प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया। प्रकृतिं स्वामधिष्ठाय सम्भवामि आत्ममायया। प्रकृतिं स्वामधिष्ठाय सम्भवामि आत्ममायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत। अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृताम्। परित्राणाय साधूनां विनाशाय च दुष्कृताम्। परित्राणाय साधूनां विनाशाय च दुष्कृताम्। धर्म संस्थापनार्थाय संभवामि युगे युगे। धर्म संस्थापनार्थाय संभवामि युगे युगे। धर्म संस्थापनार्थाय संभवामि युगे युगे। जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः। जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः। जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः। त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। वीतराग भय क्रोध मन्मया मामुपाश्रिताः। वीतराग भय क्रोध मन्मया मामुपाश्रिताः। वीतराग भय क्रोध मन्मया मामुपाश्रिताः। बहवो ज्ञान तपसा पूता मद्भावमागताः। बहवो ज्ञान तपसा पूता मद्भावमागताः। बहवो ज्ञान तपसा पूता मद्भावमागताः। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः। काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः।
काङ्क्षन्तः कर्मणा सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्य कर्तारमव्ययम् तस्य कर्तारमपि मां विद्य कर्तारमव्ययम् तस्य कर्तारमपि मां विद्य कर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते इति मां योऽभिजानाति कर्मभिर्न स बध्यते इति मां योऽभिजानाति कर्मभिर्न स बध्यते किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः किं कर्म किमकर्मेति कवयोऽपि अत्र मोहिताः किं कर्म किमकर्मेति कवयोऽपि अत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे अशुभात् तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात् तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात् कर्मणो ह्यपि बोद्धव्यं बोद्धव्यं च विकर्मणः कर्मणो ह्यपि बोधव्यं बोधव्यं च विकर्मणः कर्मणो हि अपि बोधव्यं बोधव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः अकर्मणस्य बोधव्यं गहना कर्मणो गतिः अकर्मणस्य बोधव्यं गहना कर्मणो गतिः कर्मण्यकर्म यः पश्येद कर्मणि च कर्म यः कर्मण्यकर्म यः पश्येद कर्मणि च कर्म यः कर्मण्यकर्म यः पश्येद कर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्मकृत् स बुद्धिमान् मनुष्येषु संयुक्त कृष्ण कर्मकृत् स बुद्धिमान् मनुष्येषु संयुक्त कृष्ण कर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यत चित्तात्मा त्यक्तः सर्वपरिग्रहः निराशीर्यत चित्तात्मा त्यक्त्वा सर्वपरिग्रहः निराशीर्यत चित्तात्मा त्यक्त्वा सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे